नमो अर्हन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्जायाणं नमो लोये सव्वसाहुणं ऐसो पञ्चनमुक्कारो सव्वपावपणासणो मङ्गलानं च सव्वेसिं पडमं हवै मङ्गलम् नमो अर्हन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्जायाणं नमो लोये सव्वसाहुणं ऐसो पञ्चनमुक्कारो सव्वपावपणासणो मङ्गलानं च सव्वेसिं पडमं हवै मङ्गलम् नमो अर्हन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्जायाणं नमो लोये सव्वसाहुणं ऐसो पञ्चनमुक्कारो सव्वपावपणासणो मङ्गलानं च सव्वेसिं पडमं हवै मङ्गलम् नमो अर्हन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्जायाणं नमो लोये सव्वसाहुणं ऐसो पञ्चनमुक्कारो सव्वपावपणासणो मङ्गलानं च सव्वेसिं पडमं हवै मङ्गलम् नमो अर्हन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्जायाणं नमो लोये सव्वसाहुणं ऐसो पञ्चनमुक्कारो सव्वपावपणासणो मङ्गलानं च सव्वेसिं पडमं हवै मङ्गलम् अविधि आशात्ना मिच्छामि दुक्कडम्।